राधे राधे। जय गौरी शंकर सीताराम, जय पार्वती शिव सीताराम। आज मैं आपको गोपाल सहस्रनाम का पाठ करके सुनाऊंगी। यह बहुत ही फलदायी स्त्रोत है। इसको आप पढ़कर अपनी सारी मनोकामनाएं पूरी कर सकते हैं। और शरद पूर्णिमा आ रही है, शरद पूर्णिमा पर आप इसका श्रवण पाठन जरूर करें। आपकी सारी मनोकामनाएं पूरी होंगी। राधे श्याम आपसे ज़रूर खुश होंगे। यह जो गोपाल सहस्त्रनाम स्त्रोत है, यह पार्वती जी को शंकर जी ने बताया था। इसका गुण रहस्य शंकर जी ने पार्वती जी को सुनाया था और उन्होंने कहा था यह समस्त मनोकामनाओं को पूरा करने वाला है। चलिए हम गोपाल सहस्त्रनाम स्तोत्र का पाठ प्रारंभ करते हैं और आप भी इसे सुनकर भगवान श्री कृष्ण जी के सामने, राधा कृष्ण के सामने अपनी हाजिरी लगाइए और इसको सुनकर आप भी अपनी सारी मनोकामनाएं पूरी कीजिए। गोपाल सहस्त्रनाम स्तोत्र। श्री गोपाल सहस्त्रनाम स्तोत्र पाठ प्रारंभ। इसमें इनकी जो मंत्र दिए हुए हैं, श्लोक दिए हुए हैं और उनका अर्थ भी दिया हुआ है, लेकिन हम अर्थ नहीं पढ़ेंगे, हम सिर्फ स्तोत्र पढ़ेंगे। क्योंकि यदि मैं आपको हिंदी में अर्थ भी इसके पढ़कर सुनाऊंगी तो वीडियो बहुत लंबा हो जाएगा, इसीलिए मैं आपको सिर्फ श्लोक पढ़कर ही सुनाऊंगी। इसमें श्री कृष्ण जी के 1000 नाम दिए हुए हैं इन श्लोकों में, और आज हम वह भगवान श्री कृष्ण के 1000 नामों का वर्णन सुनते हैं। श्री गोपाल सहस्त्रनाम स्तोत्र पाठ प्रारंभ। ओम क्लीं देवः काम देवः काम बीज शिरोमणिः श्री गोपालो महीपालः सर्व वेदोंत पारगः धरणीपालको धन्यः पुंडरीकः सनातनः भूतिर्भूपतिः शास्ता प्रहर्ता विश्वतो मुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान जगज्जीवो जगद्धाता जगद्भर्ता जगद्वशुः मत्स्यो भीमः कुहुभर्ता हर्ता बारह मूर्तिमान नारायणो हृषीकेशो गोविन्दो गरुणध्वजः गोकुलेन्द्रो महाचन्द्रः सर्वरिप्रियकारकः कमलामुखलोलाक्षः पुण्डरीक शोभावहः दुर्वासाः कपिलो भौमः सिन्धु सागरसङ्गमः गोविन्दो गोप्तिर्गोत्रः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धन वरप्रदः नन्दादि गोकुल त्राता दाता दारिद्र्य भजनः सर्वमंगलदाता चा सर्वकाम प्रदायकः आदिकर्ता महीभर्ता सर्वसागर सिंधुजः गजगामी गजोद्धारी कामी काम कलानिधिः कलंकरहितश्चंद्रो बिंबाशयो बिंबसत्तमः मालाकारः कृपाकारः कोकिलाश्वरभूषणः रामो नीलांबरो देवो हलि दुर्मदमर्दनः सहस्राक्ष पुरीभेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलाराति प्रपूजकः कुमारी वरदायी चा वरेण्यो मीन कैतनः नरो नारायणो धीरो राधापति रुदारधिः श्रीपतिः श्रीनिधिः श्रीमान मापतिः प्रतिराजः वृंदापतिः कुलं ग्रामी धामी ब्रह्मा सनातनः रेवतीरमणो रामश्चंचलोचनः रामायण शरीरो यम रामो रामः श्रीरामः पतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधारात यिताराधि राधाचित्र प्रमोदकः राधालिंगन सम्मोहो राधा नर्तन कौतुकः राधा संजात संप्रीतो राधा काम फलप्रदः रामो दाशरथी रामो भृगुवंश समुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभज्जनः वृषभानुर्भवो भावः काश्यपीः करुणानिधिः कोलाहलो हलि हाली हलि हलधर प्रियः राधामुखाब्जमार्तण्डो भास्करो रविजो विधुः विधिर्विधाता वरुणो वारुणो वारुणीप्रियः रोहिणी हृदयानन्दो वसुदेवो वसुदेवात्मजो बली नीलांबरो रोहिणेयो जरासंधवधोऽमलः नागो नवाम्भो विरुदो वीरहा वरदो बली गोपथो विजयी विद्वान् शिपिविष्टः सनातनः परशुराम वचोग्राही वरग्राही शृगालः दमघोषोपदेष्टा चा रथग्राही सुदर्शनः। वीरपत्नी यशस्त्राता जराव्याधि विघातकः द्वारकावासस्तत्त्वज्ञो हुताशन वरप्रदः। यमुना वेग सहारी नीलांबर धरः प्रभुः विभुः सरासनो धन्वी गणेशो गणनायकः। लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंश विनाशनः वामनो वामनी भूतो अवामनो वामनारूहः। यशोदानन्दनः कर्ता यमलार्जुन मुक्तिदः उलूखली महामानी दामवद्वाहयी शमी। भक्तानुकारी भगवान केशवो अचल धारकः केशिहा मधुहा मोही वृषासुर विघातकः। अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान कंस मृत्युर्महामखी। अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यश्च चन्द्रकोटिसुशीतलः। रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः। कमली कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभयपुरन्दरः। सौभाग्याधिकचित्तोऽयं महामायी मदोत्कटः तारकारिः शूरत्राता मारीचक्षोभकारकः। विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः। सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी साकेतपुरवासनः। चन्द्रावलीपतिः कुलः केशी कंसवधोऽमरः माधवो मधुहा माधवी माधवीको माधवी विभुः। मुज्जाटविगाहमानो धनुष्कारी धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः। तथा तालवनोद्देशी भाण्डीरवनषट्खः तृणावर्तकथाकारी वृषभानुसुतापतिः। राधाप्राणसमो राधावदनाब्जमधुव्रतः गोपीरञ्जन दैवज्ञो लीलाकमलपूजितः। क्रीडाकमलसन्दोहो गोपिकाप्रीतिरञ्जनः रज्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः। कामः कामारि भक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः। अम्बुजो ब्रह्मा साक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः। पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहीलो ग्रही। गणाश्रयो गणाध्यक्षः क्रीडीकृत जगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभो धुरी। भ्रमरः कुन्तीसुतरक्षी महामखी यमुनावरदाता च काश्यपस्य वरप्रदः। शङ्खचूडवधोद्दामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामोऽत्रिरामो वनजो जयः। फाल्गुनः फाल्गुनसखो विराधवधकारकः रुक्मिणीप्राणनाथश्च सत्यभामा प्रियंकरः। कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अङ्कुशो भूशुरो भामो भामको भ्रामको हरिः। सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्याः प्रभुः। महाधनो महावीरो वनमालाविभूषणः तुलसीदामशोभाढ्यो जालन्धरविनाशनः। शूरः सूर्यो मतण्डश्च भास्करो विश्वपूजितः रविस्तमोहावहिनश्च वाडवो वडवानलः। शूरः यानी जो एक असाधारण योद्धा हैं, सूर्यः सूर्य रूप होकर संसार को प्रकाश देते हैं, मृतंड जो आदिवासी हैं, भास्कर है जो अपने प्रकाश से संसार को प्रकाशित करते हैं, विश्व पूजित है जिनका समस्त विश्व पूजन करता है, रविस्तमोहा जो अंधकार को नाश करने वाले सूर्य स्वरूप हैं, वनहिश्च जो अग्नि रूप भी हैं, वाडवह जो ब्राह्मण रूप हैं, वडवानलह जो वडवानल अग्नि होकर समुद्र को सोखते हैं, दैत्य दर्प विनाशी चा गरुणो गरुणाग्रजः गोपीनाथो महीनाथो वृंदानाथो अवरोधकः। दैत्य दर्प विनाशी जो दैत्यों के घमंड को दूर करने वाले हैं, गरुणः जो स्वयं गरुण हैं, गरुणाग्रजः गरुण के अग्रज अर्थात सूर्य के सारथी अरुण भी हैं, गोपीनाथ जो गोपियों के स्वामी हैं। महीनाथ है जो समस्त पृथ्वी मंडल के अधिपति हैं, वृंदानाथ है जो वृंदा के पति हैं, अवरोधक है जो भक्तों की विपत्तियों को दूर करते हैं। प्रपंची पंच रूपश्च लता गुल्मश्च गोप्ति है, गंगा च यमुना रूपो गोदा वेत्रवती तथा। प्रपंची जिनको प्रपंच विशेष प्रिय है, पंचरूप है जो मृत्यु स्वरूप है, लता गुल्मश्च जो लताओं शाखाओं में भी रूप से विद्यमान रहते हैं, गोपती है जो गौओं की रक्षा करते हैं, गंगा जो जगत को पवित्र करने वाली गंगा के भी रूप विद्यमान है, यमुना रूप है जो यमुना जमुना रूप से भी संसार में विद्यमान है, गोदा जो शरीत रूप पुण्य प्रवाह है, वेत्रवती जो वेत्रवती के रूप में रहते हैं, कावेरी नर्मदा तापी गंडकी सरयूस तथा राजसस्ता मशय शतवी शर्वांगी शर्वलोचन। कावेरी नर्मदा तापी गंडकी सरयू जो इन सब नदियों के रूप से संसार में निवास करते हैं। राज सस्ताम सत्वी जो रजोगुण तमोगुण और सतोगुण इन तीनों गुणों से युक्त हैं, सर्वांगी जिनके समस्त अंग हैं, सर्वलोचन है जो एक स्थान पर रहकर भी सारे संसार को देखते हैं, सुधामयो अमृतमयो योगिनी बल्लभ शिव बुद्धो बुद्धिमताम श्रेष्ठो विष्णुर जिष्णु सचिपति है। सुधामय है जो अमृतमय रूप हैं, अमृतमय जो सुधामय और अमृतमय हैं, योगिनी जो योगिनियों का सार हैं, बल्लभ जो 64 योगिनियों के स्वामी हैं, शिव जो कल्याण स्वरूप हैं, बुद्ध है जो पूर्ण ज्ञान रूप हैं, बुद्धिमताम बुद्धि व मति से परे हैं, श्रेष्ठ है जो संसार में सर्वश्रेष्ठ हैं, विष्णु जो सर्वव्यापक हैं, जिष्णु जो जयशील हैं, सचिपति जो इंद्राणी के पति हैं। वंशी वंशधरो लोको विलोको मोहनाशनय रव रावो रवो रावो वालो बाल बलाह कह। शिवो रुद्रो नलो नीलो लांगुली लांगलाश्रयः ना पारदः पावनो हंसो हंसारणो जगतपति। मोहिनी मोहिनो माया महामायो महामखी वृषो वृषा कपिः कालः काली दमन कारकः। कुब्जा भाग्य प्रदो वीरो रजक्षय कारकः कोमलो वारुणो राजा जलजो जलधारकः। द्वारकः सर्वपापघ्नः परमेष्ठी पितामहः खंगधारी कृपाकारी राधा रमण सुंदरः। द्वादशारणे संभोगी शेषनांग फणालयः कामः श्यामः सुखः श्रीदः श्रीपतिः श्रीनिधिः कृतिः। हरेर्हरो नरो नारो नरोत्तम इषु प्रियः गोपाली चित्तहर्ता च कर्ता संसार तारकः। हरिह जो सुख दुख द्वंद्व को दूर कर देते हैं, हरह जो संकर स्वरूप है, नरह जो मनुष्यों में भी अंश रूप से विद्यमान रहते हैं, नारह जो जीव समूह के आश्रय हैं, नरोत्तमः जो मनुष्यों में श्रेष्ठ हैं, ईशु प्रिय है जिन्हें धनुर्विद्या से विशेष प्रेम है, गोपाली चित्तहर्ता जो गोपियों का मन हरते हैं, कर्ता है जो सब कुछ कर सकते हैं, संसार तारक है जो संसार का उद्धार करते हैं। आदिदेवो महादेवो गौरी गुरुर्नाश्रयः साधुर माधुर विधुर धाता त्राता अक्रूर पारायणः। रोलंबी चा है ग्रीवो वानरारिर्वनाश्रयः वनम वनी वनाध्यक्षो महावैद्यो महामुनिः। श्यमन्तकमणि प्राज्ञो विज्ञो विघ्न विघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनः प्रियः। वर्धन्यो वर्धनो वर्धि वार्धन्यः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृंदारक जनप्रियः। गोपाल रमणी भर्ता सांब कुष्ठ विनाशनः रुक्मिणी हरणः प्रेमी चंद्रावलीपतिः। श्रीकर्ता विश्वभर्ता च नरो नारायणो बलि गणो गणपतिश्चैव दत्तात्रेयो महामुनिः। व्यासो नारायणो दिव्यो भव्यो भावुकधारकः श्वः श्रेयसं शिवं भद्रं भावुकं भविकं शुभम्। शुभात्मकः शुभः शास्ता प्रशास्ता मेघानादः ब्रह्मण देवो दीना नामुद्धारक रणक्षमः। कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः। नंदो नंदी महानंदी मादो मादनकः किली मिली हिली गिली गोली गोलो गोला लयो अंगुली। गुग्गुली मार्की साखी वटः पिप्लकः कृति मिलेच्छः कालहर्ता च यशोदा यश एव च। अच्युतः केशवो विष्णुर् हरिः सत्यो जनार्दनः हंसो नारायणो नीलो लीनो भक्त परायणः। जानकी वल्लभो रामो व्रामो विघ्ननाशनः सहस्रांशुर्महाभानु वीरबाहुर्महोदधिः। समुद्रो अब्धिर्कूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः। सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गयो द्विषप्रियः। कमलाश्वतरो रामो रामायण प्रवर्तकः नौर्दिवो दिवशो दिव्यो भव्यो भावी भयापहः। पार्वती भाग्य सहितो भ्राता लक्ष्मी विलासवान विलासी साहसी सर्वी गर्वी गर्वित लोचनः। मुरारिर्लोक धर्मज्ञो जीवनो जीवनान्तकः यमो यमारिर्यमनो यामी याम विधायकः। वंशुली पांसुली पांसुः पाण्डुरर्जुन वल्लभः ललिता चंद्रिका माली माली मालम्बुजाश्रयः। अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिः प्रभु मणिर्दिनमणिश्च केदारो बद्रीश्रयः। बद्रीवन सम्प्रीतो व्यासः सत्यवतीसुतः अमरारिनिहन्ता च सुधा सिन्धुर्विधुदयः। चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीधर श्रीदेवो देवकीसुतः। श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो अप्रमेयात्मा केशवो गरुणध्वजः। नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो देववैद्यो दयानिधिः। भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणो नित्यो निर्विकल्पो निरञ्जनः। निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः। क्षणावनि सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः। देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः शङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः। अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्माणनायको नित्यो नीलजीमूतसन्निभः। कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः हृषीकेशः पीतवासा वासुदेव प्रियात्मजः। नन्दगोपकुमारार्यो नवनीताशनः प्रभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः। अनिरुद्धश्चक्ररथः शार्ङ्गं पाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः। वृन्दावनचरः शौरिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमः साहसो बहुविक्रमः। शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसंहारी पूतनारिर्नरकेसरी। पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुः प्राज्ञो प्रतक्रियः स्वप्नवर्धनः। गुरु जो जगत के गुरु हैं, साक्षी जो सबके पाप पुण्य के साक्षी हैं, प्रत्यगात्मा जो चारों ओर विद्यमान है, सदाशिव है जो सदा पवित्र हैं, अप्रमेय है जिनका कोई परिमाण नहीं है, प्रभु जो सबके स्वामी हैं, प्राज्ञ है जो प्रतीक विषय के पूर्ण पंडित हैं, अप्रतक्रिय बार बार तर्क करने पर भी बुद्धि जिनके पास तक नहीं पहुंच पाती, स्वप्नवर्धन है जो अंत समय में सबको महानिद्रा में लय कर लिया करते हैं। धन्यो मान्यो भावो भावो धीरः शांतो जगत गुरु अंतर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरु। क्षीराब्धि सैनो धाता लक्ष्मी माल लक्ष्मणाग्रजः धात्रीपतिर्मे आत्मा चंद्रशेखर पूजितः। लोकसाक्षी जगत चक्षुः पुण्यचारित्र कीर्तनः कोटि मन्मथ सौंदर्यो जगन्मोहन विग्रह। मंद स्मित तमो गोपो गोपिका परिवेष्टितः फुल्लारविंद नयन नश्चाणूरांध्र निषूदनः। इन्दीवरदल श्यामो वरही वरहावतंसकः मुरली निनादाह्लादो दिव्यमाल्याम्बराश्रयः। शुकपोलयुगः शुभ्रुयुगलः सुललाटकः कुम्भुग्रीवो विशालाक्षो लक्ष्मीमाच्छुभलक्षणः। पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्ति स्त्रीविक्रमः कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः। किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः। मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः। गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः। यमुना तीर संचारी राधा मनमथ वैवह, गोपनारी प्रियो दांतो गोपी वस्त्रा पहार कह। श्रृंगार मूर्ति श्रीधामा तारको मूल कारणम, सृष्टि संरक्षणोपाय क्रूरासुर विभंजनः। नरकासुर संहारी मुरारिर वैरी मर्दनः, आदित्येय प्रियो दैत्य भीकरश्चेन्दु शेखरः। जरासंध कुलध्वंसी कंसारातिः सुविक्रमः, पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः। रुक्मिणी रमणः सत्यभामा जाम्बवती प्रिय, मित्रविंदा नाग्नजिति लक्ष्मणास मुपाशिता। रुक्मिणी रमण है जो रुक्मिणी के पति हैं, सत्यभामा जाम्बवती प्रिय जो सत्यभामा तथा जाम्बवती के प्रिय पति हैं, मित्रविंदा नाग्नजिति लक्ष्मणास मुपाशितः जो मित्रविंदा नाग्नजिति और लक्ष्मणा से सेवित हैं। सुधारकर कुले जातो अनंत प्रबल विक्रमः, सर्व सौभाग्य संपन्नो द्वारकायामुपस्थितः। भद्रा शूरिसुता नाथो लीला मानुष विग्रह, सहस्र षोडश स्त्रीशो भोग मोक्षैक दायकः। वेदांत वेद्य संवेदो वैद्यो ब्रह्मांड नायकः, गोवर्धन धरो नाथः सर्वजीव दयापरः। मूर्तिमान सर्वभूतात्मा आर्तत्राणपरायणः, सर्वज्ञः सर्वसुलभः सर्वशास्त्र विशारदः। षड्गुणैश्वर्य संपन्नः पूर्णकामो धुरंधरः, महानुभावः कैवल्यदायको लोकनायकः। आदि मध्यांत रहितः शुद्ध सात्विक विग्रह, अशमानः समस्तात्मा शरणागत वत्सलः। उत्पत्ति स्थिति संहार कारणम सर्व कारणम गंभीर सर्वभावज्ञः सच्चिदानंद विग्रह। विश्वक्सेनः सत्यसंधः सत्यवाक् सत्यविक्रमः, सत्यव्रतः सत्यरतः सर्वधर्म परायणः। आपन्नार्थी प्रशमनो द्रौपदीमान रक्षकः, कंदर्पजनकः प्राज्ञो जगन्नाटक वैभवः। आपन्नार्थी प्रशमनः जो आपदग्रस्त जनों की पीड़ा को दूर करते हैं, द्रौपदी मान रक्षक है जिन्होंने दुखिनी द्रौपदी की भरी सभा में लाज रखी थी, कंदर्प जनक है जो कामदेव को जन्म देने वाले हैं, प्राज्ञ है जो एक असाधारण विद्वान है, जगन नाटक वैभव है जो संसार रूप नाटक के वैभव रूप हैं। भक्तिवश्यो गुणातीत है सर्वैश्वर्य प्रदायक, दम घोष श्रुतद्वेषी बाणबाहु विखंडन। भीष्म भक्ति प्रदो दिव्य कौरवान वयनाशनः, कौन्तेय प्रियबंधुश्च पार्थ स्यंदन सारथी है। नारसिंहो महावीर स्तंभ जातो महाबलः, प्रहलाद वरदः सत्यो देव पूज्यो अभयंकरः। उपेंद्र इंद्रावर्जो वामनो बलिबंधनः, गजेंद्र वरदः स्वामी सर्वदेवन मशकृतः। शेष पर्यंक शयनो वैनते रथो जयी, अव्याहत बलेश्वर संपन्नः पूर्ण मानसः। योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः, योगी हृत पंकजा वाशो योग माया शमन्वितः। नादबिंदु कलातीतश्चतुर्वर्ग फलप्रदः, सुषुम्ना मार्ग संचारी देहस्यांतर संस्थितः। देहेन्द्रिय मनः प्राण साक्षी चेतः प्रसादकः, सूक्ष्मः सर्वगतो देही ज्ञान दर्पण गोचरः। तत्त्वतिरात्मको अव्यक्तः कुंडली समुपाश्रितः, ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतकिल्मः। श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः, सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। समस्त भुवनाधाराय समस्त प्राणरक्षकः, समस्त सर्वभावज्ञो गोपिका प्राणवल्लभः। नित्योत्सवो नित्यशौख्यो नित्यश्रीर्नित्यमङ्गलः, विहुहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः। पूर्णानन्द घनीभूतो गोविस्धरो हरिः, कलाप कुसुम श्यामः कोमलः शांत विग्रहः। गोपांगना व्रतो अनंतो वृंदावन समाश्रयः, वेणुवादरतः श्रेष्ठा देवानां हितकारकः। बालक्रीडा समासक्तो नवनीतस्य तस्करः, गोपाल कामिनी जारश्चौर जार शिखामणिः। परज्योतिः पराकाशः परावाशः परिस्फुटः, अष्टादशाक्षरो मंत्रो व्यापको लोकपावनः। सप्तकोटि महामंत्र शेखरो देवशेखरः, विज्ञान ज्ञान संधानस्ते जो रा सिर जगतपति है। भक्त लोक प्रसन्नात्मा भक्त मंदार विग्रह, भक्त दारिद्र्य दमनो भक्तानां प्रीतिदायकः। भक्ताधीन मनः पूज्यो भक्तलोक शिवंकरः, भक्ताभीष्टप्रदः सर्वभक्ता घोग निक्रंतनः। अपार करुणा सिंधुर भगवान भक्त तत्परः। इति श्री राधिका सहस्रनाम कीर्तनम। अपार करुणा सिंधु जो अपार दया के सागर हैं, भगवान जो सर्वसंपत्तिशाली हैं, भक्त तत्पर है जो सदा भक्तों का कल्याण करने में तत्पर रहते हैं। इति श्री गोपाल सहस्त्रनाम स्तोत्र पाठ समाप्तम्। मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत् पूजितं मया देवी परिपूर्णं तदस्तु मे। भगवान, हे प्रभु, हे ईश्वर, हे राधा रानी, हे गोविंद, आप हमसे जो भी हमसे गलती हुई हो हमें क्षमा कीजिएगा। पाठ करने में जो भी अशुद्धियाँ हुई हों उन सबको क्षमा कीजिएगा। हम आपके बच्चे हैं, हम आपकी संतान हैं, हम कुछ नहीं जानते, हम पर आप अपनी कृपा दृष्टि बनाए रखिएगा। शरद पूर्णिमा के दिन इस पाठ को आप ज़रूर सुनिएगा, इस गोपाल सहस्त्रनाम स्तोत्र को आप ज़रूर सुनिएगा। इससे सारे पाप, सारे सुख प्राप्त होते हैं, सारे पाप नष्ट हो जाते हैं, सभी दुख दूर होते हैं। राधे श्याम, जय गौरी शंकर सीताराम, जय पार्वती शिव सीताराम। भगवान आपकी साधे राधे।